ओ क्ली ग्लौंग नम वरवरदर्वजन नय स्वाहा ओम ऐं श्रीमात्रेन्वग्यून् ओं नम शिवाय ओम ओम श्री नमः स्वामिने ओं श्रां मं दत्तात्रेय मईं ओम राम धोम त्रम गण ओं नम शिवाय वेणुदत्तात्रेय नम ओम ऐं द्रौ भ्रूँ श्रीं वेणुदत्तल नम ॐ ह्रीं रां ह्रीं रां विष्णुशक्तये नमकमलालस्मिरुचक्रमा नमः ॐ नमो वेङ्कटेशाय नमः शिवाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ ह्रीं गृणीसूर्याय नमः ॐ ह्रीं गृणीसूर्याय नमः य नमः सूर्यनमस्कार मन्त्रम् ॐ ध्याये सदा सवितृमण्डलमजवर्ती नारायण सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी वपुः द्रुतशङ्कचक्रः ॐ जाये सदा सवितृमण्डलमध्यवर्ती नारायणसर्षिजासनसन्निविष्टः केयूरवान्मकरकुण्डलवान् किरीटी हरिहरीरण्मयवपुधृतशङ्खचक्रः ॐ मित्राय नमः ॐ रवये नमः ओम सूर्याय नमः ओम भावानवे नमः ओम खगाय नमः ओम पूष्णे नमः ओम हिरण्यगर्भाय नमः ओम मृदये नमः ओम आदित्याय नमः ओम सवित्रे नमः ॐ आर्याय नमः ॐ भास्कराय नमः आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयोः प्रज्ञां बलं वीर्यं तेजस्तेषाञ्च जायते ॐ सूर्यनमस्कारमन्त्रं सम्पूर्णम् ॐ आदित्याय च शोभाय मङ्गलाय बुधाय च राघवे केतवे नम ॐ ह्रीं सूर्याय नमः ॐ ह्रीं सूर्याय नमः ॐ ह्रीं सूर्याय नमः ృి సూర్యాయ నమ సూర్యమండల అష్టతమని కూడా విలువబడే సూర్యమండల స్తోత్రం సూర్యభగవాని స్థుతించే ఒక శ్లోకం సూర్యమండల స్తోత్రం ఆదిత్య హృదయంలోని సూర్యుడు చీకటిని వ్యాధులను నాశనం చేసేవాడు సూర్యమండల స్తోత్రం క్రమం తప్పకుండా లేదా వారానికి ఒకసారి ముఖ్యంగా ఆదివారం నాడు జపించడం వల్ల మీ పాపాలు నాశనం అవుతాయి మరియు మీ ఆరోగ్యం శాంతి మరియు జీవితంలో ఆనందం లభిస్తాయి సూర్యమండల స్తోత్రాన్ని అత్యంత భక్తితో జపించండి వినండి సూర్యమండల స్తోత్రం నమోస్తు సహస్రశాన్విత సంభవాత్మనే सहस्र योगोद्भव भाव भागिनी सहस्र संख्या युद दारिणी दा नम कर्मंडलम दीप्ति करम विशाल रत्न प्रभम दीव्रम तीव्रमनादिपम दारिद्र्य दुख क्षय कारण दारिद्र दुख क्षय कारण पुनः यन्मण्डलं देवगणैषु पूजितं विप्रैसुचुकं भावनमुक्तिकोविदं तं देवदेवं प्रणवामि सूर्यं पुना तु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानगणं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं

पुनातु तु मां तत् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगदुशांचाः पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमच्चलोके यत्कालकालाद्यरूपं पुना तु मां तत्सवितुर्वरेण्यम् इति पूर्यमण्डलस्तोत्रम् सम्पूर्णम् ॐ ह्रीं घृणिसूर्याय नमः ॐ ह्रीं गृणिसूर्याय नमः ॐ ह्रीं गृणिसूर्याय नमः इति श्रीभविष्यत्तरपुराणे रे कृष्णार्जुन संवाद ओम ओम ह्रीं घृणी सूर्याय श्री सूर्य कवच याज्ञवल्यवाचुष्वनिषादूला सूर्य कवचं शुभम शिरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमानमुकुटं पुरन्म पुरन्मकरकुण्डलं ध्यात्पा सहस्रकिरणं श्रोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटं मेऽमितद्युतिः नेत्रे दिनमणिः पातु श्रवणे सवनिवासरेश्वरा ग्राणम घामा ग्रोने पातु वदनम वेदवागना ये क्वाम्य मानदर पातु कंठम्य सुरवंदिता कंदो प्रभाकर पातु वच्च पातु जनप्रिया पातु पादु द्वादशात्मा अर्वाहगम रगलेश्वरा पूर्यर्षात्मकं सौत्रम

सूर्य सूर्यकोत्रपोत ओं ह्रीं सूर्याय नम ओं ह्रीं सूर्याय नम ओं ह्रीं गृणीसूरियाय नम ओं मर्काय नम मिरा नम ओकाय नम ओम मित्रा नम ओम मर्काय नम ओम मित्राय नम आरोग्यम भास्करादिक्षेत आरोग्यम भास्करादिक्षेत आरोग्यम भास्करादिक्षेत सूर्य कवचम संपूर्ण लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 हे ये स्तोत्र विंटू उन्नट्लयिते आयुरारोग्य ऐश्वर्याभिवृद्धि कलुगुतुंदि निरपेमानंगा वेलुगुतारु ఎటువంటి ఆపదులు దగ్గర శుభం భూయ